श्रीमद्भ्यः रङ्गनाथशर्ममहोदयेभ्यः सादरं नमो नमः। इदानीं कतिचन प्रश्नाः श्रीमत्प्रति पृच्छ्यते मया। श्रीमतां बाल्ये संस्कृताध्ययनं प्रति कथं प्रेरणा लब्धा? प्रथमम् अस्य प्रश्नस्य उत्तरं दीयते। मया संस्कृतभाषा अभ्यसनीया इति इच्छा पूर्वं नाभूत्। लोयर् सेकेण्डरी इति एग्जामिनेशन् तत्र आसीत्। तावत्पर्यन्तमेव मया प्रथमम् अध्ययनं कृतं। यदा लोयर् सेकेण्डरी परीक्षायाम् अहम् उत्तीर्णो अभवम् तदा हैस्कूल् प्रौढशाला तां प्रविश्य तत्र आङ्ग्लभाषा अभ्यसनीया इत्येव मम इच्छा अभवत्। परन्तु मम ग्रामस्य समीपे प्रौढशाला नाभवत्। अन्यत्र गन्तुं कथम् अहं शक्नुयाम्? तत्र यदि गच्छामि तर्हि भोजनादिव्यवस्था कथं? तत्र धनं दातुं मम पित्रोः शक्तिः नासीत्। तस्मात् कारणात् अहं प्रथमम् अध्ययनं कुर्याम् इति इच्छायाः कथं परिहारः इति विचारितवान्। तदा अगडि आनन्दवने काचन पाठशाला अस्ति। तत्र संस्कृतभाषा अध्याप्यते, भोजनादिव्यवस्थापि तत्र भवति। तत्र किमपि शुल्कं न देयम् इति ज्ञातं। तस्मात् कारणात् अहम् हावेरी समीपस्थे अगडि आनन्दवने अभ्यासं कर्तुं तत्र अगच्छम्। तत्र तावत् संस्कृतभाषायाः अध्ययनाय उपाध्यायाः अभवन्। परन्तु भोजनादिव्यवस्था सम्यक् नासीत्। तथापि तत्रैव अहम् अध्ययनं करोमि इति इच्छया अवसम्। मासत्रयमेव तावता महान् ज्वरः माम् आक्रम्य पीडितवान्। तेन ज्वरेण बाधितोऽहं तत्र कथम् अध्ययनं करोमि इति चिन्तया नतमस्तक आसम्। तत्र भोजनाद्यभावेन समीचीनभोजनाद्यभावेन ते ज्वराधिकं भवति। तस्मात् कारणात् इतः त्वं गृहं गच्छ इति बहवः माम् अभ्यसायन्। तत्र अध्ययनं कर्तुम् अशक्तोऽहं पुनः गृहमागतवान्। एवं स्थिते धनादिकं नास्ति। अध्ययनं कुर्यां कथमिदम् इति विचारयन् आसम्। तदा मद्गृहसमीपे केळदि इति ग्रामः वर्तते। तत्र संस्कृतम् अध्याप्यते इति ज्ञात्वा तत्र गन्तुं शक्तवान्। परन्तु
तत्र भोजनादिव्यवस्था कथम् इति विचारयन् दुःखेन आसम्। तदा मम पिता करुणया केळदिग्रामं गत्वा तत्र भोजनादिव्यवस्थायाः आनुकूल्यं कल्पितवान्। कथम् इति चेत् तत्र केशवशास्त्रिणः इति अध्यापकाः भवन्। ते एकस्मिन् गृहे भोजनादिकं कर्तुं शक्यते। तत्र भवतु सः बालकः केवलं किमपि वार्षिकं मूल्यं यदि दास्यसि तर्हि तत्र भोजनादिव्यवस्था भवति इति केशवशास्त्रिणः उक्तवन्तः। तच्छ्रुत्वा मम पिता गृहमागम्य यदि त्वं तत्र गच्छसि अत्र अन्यव्यवस्थामहं करिष्यामि इति उक्तवान्। ततः अहं केळदिग्रामं गत्वा संस्कृतम् अभ्यसितुम् आरब्धवान्। एवञ्च इच्छया इदं प्राप्तं न, अपि तु अनिच्छयैव मार्गान्तरस्य अभावात् कथमपि विद्याध्ययनं कर्तुम् इच्छामि। भवतु संस्कृतमपि अध्येष्य इत्येवं भावेन संस्कृताध्ययनम् आरब्धवान् अहं। ततश्च तत्रैव मम आसक्तिः दृढा अभवत् अध्ययनकाले। एवञ्च तत्र पाठशालायां काव्यपरीक्षां दातुम् इच्छया काव्यपरीक्षायाम् अहम् उपाविशम्। तत् काव्यपरीक्षा अभवत्। ततः अध्ययनेच्छया अहं बेङ्गळूरुनगरम् आगतवान्। अत्र संस्कृतमहापाठशालां प्रविश्य स्वेच्छयैव अध्ययनं कर्तुम् आरब्धवान्। महान्तविघ्नः अभवन्, परन्तु अहं हठेन आरब्धवान्। क्रमेण आङ्ग्लभाषापेक्षया संस्कृताध्ययनमेव वरम् इति भावना मयि उदभूत्।